श्री गुरुभ्यो नमः हरिः ओजानम्बुदकणादिशितं कवित्तजम्बुफलसारभक्षितम् उमाश्रुतं शोकविनाशकारण नमामि विघ्नेश्वरपादपङ्कज दले चूदपणेक्षुगबुद्धम् भालसूर्यप्रभम् देवम् वन्दे भालकणादिवम् वां भरतरं विष्टुम् सचिवर्णं सदर्भुजम् प्रसन्नवदनम् द्याहेत् सर्वविघ्नोपशान्त हे संविदयाः प्राणानायम्या भूर्भवःसु भरा ॐ भूः ॐ भुवः ॐ सुवः ॐ महग ॐ जनः ॐ सत्यं तत्सपदर्वरे एण्यं देवस्य धीमहि धियो धियोणः प्रजोदया आधे वोमापह ज्योतिरषग अमृतं ब्रह्म भूर्भवःसु भरा वो ममोपार्त समस्त दुरिद अक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थं शिवशिव शम्भोराज्ञया प्रवर्तमानस्य आद्यब्रह्मणः द्वितीयपराधे स्वेदवराह कल्पे वैवस्वत मन्वन्धरे अष्टाविंशमे सतीयुगे प्रथमे भादे देवे, भारत भारतपुरुषे मलेशिया मेरोः दक्षिणे पार्श्वे सः अप्ते अस्मिन् वर्तमाने व्यापकारिके प्रभवाद्याः षष्ट्याः संवत्सराणां मध्ये शुभकरणशुभलग्न एवङ्गुण सकलविशेषेण वसिष्ठायाम् अस्यां मम कुटुम्बस्य क्षेमाभिः प्रिद्ध्यर्थं धनकणक वस्तुः वाहन अभिवृद्ध्यर्थं सिद्ध्यर्थं श्रीसिद्धिविनायक प्रसाद सिद्ध्यर्थं गृहदोष चाल्यदोष विषभूत विनाशनार्थं मध्ये मध्ये सम्भावित अवदुम्बर वृक्षराक्षस स्तम्भन मोहन मरणयन्त्र तन्त्रप्रयोग अभिजाकृत्य, रोगप्रतिभान्त अनेक भूतप्रेद पिशास ब्रह्मराक्षस दुष्टग्रह दोषनिवारणात्रदा प्राप्त सिद्ध्यर्थं सर्वोभरोग्याधि நிவாரனார்த்தரதம் சித்யர்தம் சகலஜ்வராடி நிவர்யத்தம் அனு SAMிக்கமானச்ய நியாய கார்யேசு ஜயக்கரதே தேன லக்க நோப சுபகரத்தேன சகல HARRIS சித்யர்த்தம் மமன் இகஜனனி பிராப்ததா అనుష్టమాన సమస్త మంగళకార్యు నిర్విఘ్నత పరిసమాప్త్యర్థం దుర్చప్న దుర్గుణ దుర్భీతి మహాప్రీతి మానస ఈప్సి సిద్ధ్యర్థం జాతకవాచాదు జన్మాణు జన్మ నక్షత్రవేశు అంగాదికే సముదాబ వదనసంగారక लग्नोपकारादि शङ्कटप्राप्तसिद्ध्यर्थं दशावृद्धि चक्रादश उल्दाजक सब्दाविंशमे सदीद, नक्षत्र जनितदोष निवारणार्थदा ब्रह्मस्ते जग अभिवृद्धि ज्ञानवैराग्य पुरुषाद्य सिद्ध्यर्थं सकलदेवदास्वरोविणे नमः परिपूर्ण अनुग्रह प्रसादगाय सिद्ध्यर्थं गुरुचाप पितुर्चाप तेचाप पुनराद्रज विमोर्धन कुलदेवता इष्टदेवता परिपूर्णकृपाकटाक्ष सिद्ध्यर्थं मम कुटुम्बस्य मानसकार्येषु अन्योन्यः प्राप्तिभिः सिद्ध्यर्थं श्रीवल्लभाम्बिका समेध श्री सकलसिद्धिविनायकपरिपूर्णकृपाकटाक्षसिद्ध्यर्थं श्रीवल्लभाम्बिका श्री महागणपति सकलदेवदास्वरूभिणे शिवासनाय नमः अष्टोत्तरभूजाम् आध्यगरिष्ये अभोवस्यस्य वस्य ध्यानं समर्प्य त्रिदलम् त्रिगुणाकारम् त्रिनेत्रम् सदायुधम् त्रिजन्मभावहरम् एकविल्भम् शिवार्पणम् शिवासनाय नमः पादयोपाद्यं समर्पयामि ॐ शिवासनाय नमः अर्घ्यं समर्पयामि ॐ शिवासनाय नमः स्त्राणानन्द्रमाजमनिजं समर्पयामि ॐ शिवासनाय नमः वस्त्र यज्ञोपबीधार्त आभरणार्थक्षतान् समर्पयामि ॐ शिवासनाय नमः उपविदार्ताक्षदान् समर्पयामि ॐ नमः शिवासनायनमः आभरणार्ताक्षदान् समर्पयामि ॐ ओं शिवासनायनमः दिव्यपरिमलगन्धान्धारयामि ॐ शिवाय शिवायनमः कुङ्कुमं समर्पयामि ॐ शिवाय शिवायनमः पुष्पमालां समर्पयामि ॐ शिवाय नमः पुष्पै ॐ शिवाय नमः ॐ मगेश्वराय नमः ॐ शभवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ं वामदेवाय नमः ॐ विरूभाक्षाय नमः ं कवर्धिने नमः नीललोहिदाय नमः ॐ शङ्कराय नमः ॐ शूलभाणगे नमः ॐ ॐ्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ शिविभिष्टाय नमः ॐ अम्बिकनाथाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः ॐ सर्वाय नमः ॐ त्रिलेकेशाय नमः ॐ चिदिकण्ठाय नमः ॐ शिवप्रियाय नमः ॐ उग्राय नमः ॐ खबालिने नमः ॐ खामरगे नमः ॐ अन्धकासुरसूदनाय नमः ॐ गङ्गाधराय नमः ॐ लडाडाक्षाय नमः ॐ कालकालाय नमः ं कृपाणिदगे नमः ॐ भीमाय नमः ॐ वरशुगस्ताय नमः ओं मृगपाणवे नमः ओं जडाधराय नमः ॐ कैलासवासिने नमः ओं कवचिने नमः ओं कटोघराय नमः ॐ त्रिपुरान्तकाय नमः ॐ वृषाङ्गाय नमः ॐ वृषभारूढाय नमः वं भस्मोदुलितविग्रहाय नमः वं श्यामप्रियाय नमः वं स्वरमयाय नमः ॐ त्रिमूर्तगे नमः ॐ मनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ अभिषेण ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापतके नमः ॐ हिरण्यप्रेदशाय नमः ॐ दुरादर्शाय नमः ॐ गिरीशाय नमः ॐ गिरीशाय नमः ॐ अनेघाय नमः ॐ भुजङ्गभूषणाय नमः ॐयाय नमः ॐ गिरिधन्वने नमः ॐ गिरिप्रियाय नमः ॐ गृद्धिवासवे नमः ॐ ब्रदनाय नमः ॐ भगवते नमः ॐ प्रतिमाधिपते नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मदानवे नमः ॐ जगद्व्यापिने नमः ॐ जगत्कुरवे नमः ॐ व्यामकेशाय नमः ॐ मनोसेननाचकाय नमः ॐुविक्रमाय नमः ॐ रुद्राय नमः ॐ भूतपदके नमः ॐ स्थाणवे नमः ओमहिर्मुद्याय नमः ॐ दिगम्बराय नमः ॐ अट्टमूर्तके नमः ॐ अनेकात्मने नमः ॐ सात्विकाय नमः ॐ शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ॐ गण्डपरसवे नमः ॐ अजयाय नमः ॐ पासविमोचनाय नमः ॐ मृडाय नमः ॐ वशुपते नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अभ्ययाय नमः ॐ हरगे नमः ॐ भक्तनेत्रविदे नमः ॐ अभ्यक्ताय नमः ॐ दक्षत्वराय नमः हरगे नमः ॐ भूषतन्तुभिदे नमः ॐ अभ्यक्रकाय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपदके नमः ॐ अवर्गप्रदाय नमः ॐ अनन्धाय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः ॐ ॐ उमामगेश्वराय नमः नाणाविद परिमल पत्रपुष्पार्चनां शिवाष्टोत्तरशतनामावलि सम्पूर्णं ये तेषां धूपदेव नैवेद्यं विधाय वाम् अखोरे एभ्योदहरेभ्यगरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररुभेभ्यः शिवासनाय नमः धूपमाक्राभयामि अमृतं महाने वेदयामि वां भूर्भवस्वः तत्सवदर्वरे एं वर्गो देवः धीमहि ो न प्राणाय स्वाहा आ अपानाय स्वाहा आहानाय स्वाहा आ समानाय स्वाहा आ ब्रह्मणे स्वाहा अमृतं महा नेवेदयामि नैवेद्यानन्दम् आचमनियं समर्पयामि प्रत्यक्षदीपं दर्शयामि ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवायत्रियं वहाय त्रिपुरान्धकाय त्रिकालाक्षिकालाय कालाक्षिरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ तन्मकेशाय विद्महे वाग्विशुद्धाय धीमहे तन्ना शिवप्रजोदयादे वं शां दिशां दिशां दिः हरिः वो वो मृत्युञ्जयाय रुद्राय नीलकण्ठाय सम्भवे अमृदेशाय सर्वाय महादेवाय नमोऽस्तु ते रुद्रं पशुपतिं स्थानं नीलकण्ठम् उमापतिं नमामि सरसा देवं किन्योर्मृत्योर्गरिष्यते कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि सरसा देवं किं योर्मृत्योर्गरिष्यते अनन्तम् अव्ययं शान्तम् अक्षमालाधरं हरं नमामि सरसा देवं किं योर्मृत्योर्गरिष्यते स्वर्गापवर्गं ददारम् नमामि सृष्टिश्चकारिणं नमामिसरसादेवं किम्योर्मृत्योर्गरिष्यते गङ्गाधरं शशिधरं चन्द्राशूर्लपाणिनं नमामिसरसादेवं किम्योर्मृत्योर्गरिष्यते भस्मोदोलितसर्वाङ्गं नागाभरणभूषितं नमामिसरसादेवं किम्योर्मृत्योर्गरिष्यते अर्धनारीश्वरं देवं पार्वतीं प्राणनायकं नमामि सरसा देवं किम्योर्मृत्योर्गरिष्यते नीलकण्ठं विरूपाक्षं निर्मलं निर्वप्रथमं नमामि सरसा देवं किम्योर्मृत्योर्गरिष्यते वामदेहं महादेवं लोकनाथं जगत्कुरुं नमामि सरसादेवं किम्यार्मृत्योर्गरिष्यते त्र्यक्षं चतुर्भुजं शान्तं जडामहडद्वारिणं नमामि सरसादेव किं्यार्मृत्योर्गरिष्यते प्रलयन्ति गर्दारं अर्दकार्दमीश्वरं नमामि सरसादेवम् किं व्यामकेशं विरूवाक्षं चन्द्रालङ्कृतशेखरं नमामि सरसा देवं किं योर्मृत्योर्गरिष्यते देव, कल्पयोर्धेहि मे पुण्यं यदवायुगदोधरं नमामि सरसा देवं किं शिवोऽषाणं महादेवं वामदेवं सदाशिवं नमामि सरसा देवं किं योर्मृत्योर्गटिष्यते मार्कण्डकस्तोत्रं स्त्रिये यः पडे शिवसन्निधौ तस्य मृत्युभयं नास्ति सत्यं सत्यं वदाम्यहम् मृत्युञ्जयाय रुद्राय नीलकण्ठाय सम्भवे अमृतेशाय सर्वाय महादेवाय नमोऽस्तु देव ॐ ईशानः सर्वविद्यानां ईश्वरस्सर्वभूतानां ब्रह्मादिभर्ब्रह्मणो दिभदर्ब्रह्म शिवो मे अस्तु सदा सदाशिव सद्यो जातं ब्रबध्यामि वै नमो नमः भवे भवे नादिभवे भव स्वमां भवाद्भवाय नमः योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चंद्रमा वा आपाम पुष्पम पुष्पवान प्रजावान पशुमान भवति या येवम् वेदा योपा भायता नम्बेदा आयता नवान भवति राजा दिराजा य प्रसैक्य साधिने नमः समे कान् कामहाय मह्यम् कामेश्वरो वैश्रवणो ददातु प्रजाभ्य परिपालयन्ताम् न्यायेन मार्गेण महीम् महीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवीशस्य शालिनी देशो यौक्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः मन्त्रहीनम् क्रियाशीनम् भक्तिहीनम् गणाधिपा यत्पूजितम् तदस्तु ओम तद्ब्रह्म ओम तद्वायुहु ओम तदात्मा ओम तत्सत्यं ओम तत्सर्वं ओम तत्पुरो नमः अंतश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वशत्कारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः तम तदाप आपो ज्योतिरसो मृत ब्रह्म भूर्भुवस्सुवरूम ईशान सर्व विद्यानामीश्वर सर्वभूता ब्रह्माधिपतिर्ब्रह्मणोधिपतिर्ब्रह्मा अस्तु सदा शिव ओम शांति शांति शांति